श्री शिवमंगल स्तोत्रम्। मंगलम भगवान शंभुर मंगलम पुरुषासनः मंगलम सोम सूर्याग्नि लोचनो मम मंगलम। यन्मंगलम कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम्। मंगलम पार्वतीनाथो मंगलम जाह्नवीधरः मंगलम गिरिजादेवी मंगलम सर्वमंगलम्। गिरीन्द्रस्य च मेनायास त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मंगलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलं कार्यं तन्मे भवतु मंगलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मंगलम्। या शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संसरणात् पुंसां सर्वतो जयमंगलम्। मंगलं भगवान शंभुर मंगलं पुरुषासनः मंगलं सोम सूर्याग्नि लोचनो मम मंगलम्। यन्मंगलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम्। मंगलं पार्वतीनाथो मंगलं जाह्नवीधरः मंगलं गिरिजादेवी मंगलं सर्वमंगलम्। गिरीन्द्रस्य च मेनायास त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मंगलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलं कार्यं तन्मे भवतु मंगलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मंगलम्। या शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संसरणात् पुंसां सर्वतो जयमंगलम्। मंगलं भगवान शंभुर मंगलं पुरुषासनः मंगलं सोम सूर्याग्नि लोचनो मम मंगलम्। यन्मंगलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम्। मंगलं पार्वतीनाथो मंगलं जाह्नवीधरः मंगलं गिरिजादेवी
मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं
तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि
लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरम् भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरम् भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्
त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर् मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। इति श्री शिवमङ्गलस्तोत्रम् श्री शिवार्पणमस्तु। ओम श्री शाम्ब सदाशिवाय नमः।